नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य परिचय विषये जानीमः। तर्हि आयान्तु विषयारम्भं कुर्मः। अस्माकं देशस्य नाम भारतवर्षं भवति। अस्मिन् भारतवर्षे नानाधर्माः, संस्काराः, संस्कृतयः, विज्ञानानि, विद्याः, शास्त्राणि, ग्रन्थाः, ऋषयः, सभ्यताः प्रादुरभूवन्। एतेष्वेव विषयेषु विद्या अन्यतमा भवति। अत्रादौ 14 विद्यानाम् आविष्काराः समजनि। तदुच्यते याज्ञवल्क्यस्मृतौ। पुराणं न्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः। वेदाः स्थानानि विद्यानां। विद्याः ह्येताः 14। एतद् व्यतिरिच्य 18 विद्यानाम् उत्पत्तिः सञ्जाता इति नैषधीयचरिते श्रीहर्षः प्रथमसर्गे अवदत्। अधीति, बोधः, आचरणं, प्रचारणं 14 विद्याः तथा 14 विद्याः। विद्याद्वयमाहत्य 18 विद्याः साहित्यिकाः नैषधकाराः अङ्गीकुर्वन्ति। यथा अधीति बोधाचरण प्रचारणैः। अपि च प्राचीनार्थशास्त्रिणः चाणक्यकामान्दकादयः विद्यात्रयमङ्गीकुर्वन्ति। यथा अन्वीक्षिकी त्रयीवार्ता इति। एतासु तिसृषु विद्यासु अन्वीक्षिकी विद्या प्रधाना भवति। किमर्थमित्युक्ते एतस्यां विद्यायां विज्ञानं, ज्योतिषगणितादयः विद्याः अन्तर्भवन्ति। याश्च विद्याः साम्प्रतिकसमाजाय अत्यावश्यकी भवति। अमुस्यां विद्यायां सर्वे विषयाः लुक्कायितावस्थायां विद्यन्ते। प्राचीन भारते इयमेव विद्या अस्माकं वेदोपनिषत् पुराण ज्योतिषादिषु शास्त्रेष्वेवासीत्। किन्तु कालान्तरे इयं च विद्या लोकलोचने आगता। तत्र तावत् तैत्तरीयोपनिषदि उच्यते विज्ञानमानन्दं ब्रह्म ज्ञानविज्ञानमुक्तये। उपनिषदि यदेव विज्ञानं प्रोक्तं तत्तु क्वचित् आनन्दार्थे प्रयुक्तम्। अन्यत्र मोक्षप्राप्तेः साधनमित्यपि उक्तमस्ति। महाकवि कालिदासः स्वस्य मेघदूते खण्डकाव्ये मेघस्योत्पत्ति प्रसंगे जलविज्ञानविषये बभाण। यथा धूमज्योतिसलिलमरुताः सन्निपाताः क्वमेघाः स
कथयति आधुनिक युगे H2O द्वारा जलस्योत्पत्तिः जायते इति वैदेशिकाः अभिप्रयन्ति, किन्तु वैदेशिकेभ्यः प्राक् कालिदासः निज मेघदूत खंडकाव्ये जलविज्ञानस्य तथा वृष्टिविज्ञानस्यापि संकेतमदात्। कालिदासः एतेभ्यः वैदेशिकेभ्यः किंचित् भिन्नं विषयं प्रत्यपादयत्। धूमः, प्रकाशः, जलं, वायुः एतेषां चतुर्णां पदार्थानां मेलनेन जलस्योत्पत्तिः अथवा मेघस्योत्पत्तिः संभवति। रामायणेऽपि विज्ञानस्य प्रभावः आसीत्। तत्र हनुमान् शब्दविज्ञान विषये अथवा भाषाविज्ञान विषये स्वस्य मानसे इत्थं चिन्तयति यत् यदि अहं संस्कृतभाषाविज्ञानं कदाचित् प्रयुञ्जे तदा सीता मां रामदूत हनुमान् इति ज्ञातुं पारयेत्। यदि अन्य भाषा विज्ञान विषये अहं वदेयं तर्हि रावणः इति विचिन्त्य सीता मद बिभीयात्। अतः स संस्कृत विज्ञानं हनुमान् प्रयुक्तवान् यथा उच्यते। यदि वाचं प्रदास्यामि द्विजातिरेव संस्कृतिः रावणः मन्यमां सीता भीता भविष्यति। रामायणेऽपि पुष्पकविमानस्य विषयः आलोचितः अस्ति। तर्हि चिन्तयन्तु, राइट भ्रातृद्वयोः विमाननिर्माणात् पूर्वं रावणः पुष्पकविमानं निर्मितवान्। अतः रामायणकालेऽपि विज्ञानमेवासीत्। वेदान्तदर्शने विज्ञानमाश्रित्य साक्षादेव कश्चन कोशः विद्यते। तन्नाम विज्ञानमयकोशः भवति। अयं च कोशः पंचकोशेषु अन्यतमः अस्ति। संहितासु विज्ञानस्यापि प्रभावः नितरामवलोक्यते। तत्र भरद्वाज प्रणीत विमान संहितायां विमानस्य रचना शैली कीदृशी भवितव्या तत्सर्वमालोचितमस्ति। यजुर्वेदे शिवसंकल्प सूक्तमस्ति। तत्तु साक्षादेव मनोविज्ञानमाश्रित्यमेवास्ति। इदमेव मनोविज्ञानं विज्ञानस्यापि अंगभूतं भवति किल। तद्वन्मनसा परिक्रमा मंत्रेऽपि यजुर्वेदे विद्यते। यश्च मंत्राः मनोविज्ञान संबंधिताः भवति। अतः सर्वत्रादौ वेदे विज्ञानस्यालोचना संजाता आसीत्। वेदात् परं दर्शनेष्वपि विज्ञानस्य प्रभावः नितरामतीतरामवलोक्यते। विज्ञानवादः बौद्धदर्शनेऽपि
कश्चन प्रसिद्धः वादः विद्यते। अतः विज्ञानस्यापि उल्लेखः नास्तिकदर्शनबौद्धदर्शनेऽपि कृतो आसीत्। धर्मशास्त्रकाराः मनुः स्वस्य मनुस्मृतौ जलविज्ञानस्योत्पत्तिविषये अकथयत्। यस्मिन् समये सर्वत्र पृथिव्यां कुत्रापि किमपि नैव आसीत् तदा केवलं जलमेव आसीत्। अतः जलविज्ञानस्योत्पत्तिः सर्वादौ समभवत्। अतः उच्यते मनुस्मृतौ आपः एव ससर्जादौ। स्तोत्रग्रन्थेष्वपि अरण्यविज्ञान, भौतिकविज्ञान, आध्यात्मिकविज्ञानानां विषये सूक्ष्मेक्षिकतया विचाराः विहिताः। तत्र तावज्जयदेवस्य गीतगोविन्दे दशावतारस्तोत्रे दशावताराणां वर्णनाप्रसङ्गे दृश्यते यथा वेदान्नुद्धरते जगन्निवहते भूगोलमुद्बिभ्रते दैत्यं दारयते बलिं छलयते क्षत्रक्षयं कुर्वते पौलस्त्यं जयते हलं कलयते कारुण्यमातन्वते म्लेच्छान् मूर्छयते दशाकृतिकृतो कृष्णाय तुभ्यं नमः। महाभारते व्यासदेवः कथयति यन् महाभारते सर्वे विषयाः उपन्यस्ताः सन्ति। अत्र ये विषयाः उक्ताः नैव सन्ति ते सर्वे विषयाः कुत्र नैव सन्ति। तर्हि अत्र ये सर्वे विषयाः उक्ताः सन्ति ते सर्वे विषयाः पृथिव्यां सर्वत्र एव विद्यन्ते। अत्र ये विषयाः नोक्ताः ते च विषयाः कुत्रापि नोक्ताः तथा नान्यत्र नोपलभ्यन्ते च। अतः अत्रापि विज्ञान विषये महाभारते आलोचना विहिता एव। अतः उच्यते यन्ने हस्ति तदन्यत्र यन्ने ह्यस्ति न तत्क्वचित्। भगवद्गीतायां ज्ञान विज्ञान योगाः अध्यायोऽपि विद्यते। अतः विज्ञानस्य प्रभावः प्राचीनकाले आसीत्। इदानीम् अपि तस्य विज्ञानस्य प्रभावः नितरां दरीदृश्यते। अस्माकं ज्योतिषशास्त्रे सम्पूर्णमेव विज्ञानस्य प्रभावः परिपतति। अत्र ग्रहाणां परिक्रमा, नक्षत्राणां चलनं, चन्द्रग्रहणं, सूर्यग्रहणं, ग्रहाणां गतिः इत्येते सर्वे विषयाः सुष्ठ्वालोचिताः सन्ति। तथा इमे सर्वे विषयाः विज्ञानाश्रिताः एव वर्तन्ते। ज्योतिषशास्त्रेऽपि अस्माकं देशे नाना वैज्ञानिकाः समभुवन्। तेषु वैज्ञानिकेषु वराहमिहिरः भूतत्वविज्ञानस्य भूतत्वजलविज्ञानस्यापि आविष्कारं चकार। स कथयति यद् भूतले जलमस्ति न वा तत्तु भूमेः उपरितः ज्ञातुं शक्यते। यदि शुष्कस्थाने
वृक्षाः वर्धेरन् तर्हि तस्य वृक्षस्याधः अवश्यमेव जलं प्रचुरमात्रायां विद्यते इति वक्तुं शक्यते। तथैवार्यभट्टोऽपि ज्योतिर्विज्ञानस्य वैज्ञानिकः आसीत्। स उवाच पृथिवीं परितः सूर्यः भ्रमति, सूर्यस्य गतिः विद्यते। तं विषयं स भूभ्रमणसिद्धान्तग्रन्थे प्रत्यपादयत्। गुरुत्वाकर्षणशक्तिः तेन एव अवर्णी। भास्कराचार्यः अपि गणितशास्त्रे प्रसिद्धः वैज्ञानिकः आसीत्। स आदौ गणितस्य शून्यसंख्यायाः आविष्कारम् अकरोत्। महावीराचार्यः अपि गणितशास्त्रे सुप्रसिद्धः गणितज्ञः अभवत्। दूरात् स्थित्वा पर्वतस्योच्चतां मापयितुम् अयम् अपारयत्। ब्रह्मगुप्तः प्राचीनभारतस्य अतीव महान् गणितज्ञः बभूव। तस्य गणितशास्त्रं ग्रीक जनाः पठन्ति। यथा हिपोक्रेटिस् महोदयः ग्रीक देशे प्रसिद्धिं प्राप्नोति, तथैव अयमपि प्रसिद्धगणितशास्त्रवेत्ता भारते प्रसिद्धिम् आप्नोति। स मापनं ज्या मानकादीनामाविष्कारं सर्वादौ विदधितवान् इत्युक्ते विहितवान्। अस्मात् प्रतीयते यत् प्राचीनकाले ज्योतिषगणितशास्त्रे च अमी मूर्धन्यगणितज्ञवैज्ञानिकाश्च आसन्। एतद् व्यतिरिच्य प्राचीनभारते अनेके कृषिवैज्ञानिकाः, सम्पादकाः, व्याख्यातारः, ग्रन्थोद्धारकाः, चिकित्सकाः अपि समभूवन्। तेष्वेव चिकित्सावैज्ञानिकेषु कृषिविशारदाः रेवणाः, चिकित्साविज्ञानस्य विशारदाः चरकाः, शल्यविज्ञानस्य विशारदाः वैज्ञानिकाः सुश्रुताः, रसायनविज्ञानस्य विशारदाः नागार्जुनादयः अपि प्रख्याताः अभूवन्। साम्प्रतिककाले विज्ञानस्य क्षेत्रे बहुन्नतिः सञ्जाता। इयं चोन्नतिः तदा अपि आसीत्, किन्तु लोकलोचने नागता आसीत्। कुतः इत्युक्ते तत्काले संगणकस्य यन्त्रस्य आविर्भावः नाजनि। केवलं ताडपत्रं, भूजपत्रं, प्रस्तरादिषु जनाः लेखान् व्यलिखन्। कालान्तरे कर्गजानाम् आविष्काराः सञ्जाताः। तदनु सर्वे कर्गदेषु लेखान् लिलिखुः। संस्कृतभाषायाः प्रचारप्रसारः तत्काले सर्वत्रैवासीत्। कालान्तरे यवनानाम् आक्रमणकारणात् अस्माकम् अनेकानि पुस्तकानि नष्टानि जातानि। तथापि कानिचन ग्रन्थरत्नानि अवशिष्टान्यासन्।
तत्काले कांचन ग्रंथालयान् यवनाः विध्वंसितवन्तः यथा नालंदा ग्रंथालये 10,000 पुस्तकान्यासन् तानि सर्वाणि पुस्तकानि नष्टानि जातानि। तस्मिन् नालंदा विश्वविद्यालये नागार्जुनः एव कुलपतित्वेन कार्यमकरोत्। तेन ये ग्रन्थाः व्यलेखीषत ते सर्वे ग्रन्थाः अपि नष्टाः जाताः। अन्यान् ग्रन्थान् आङ्ग्लोजनाः लुण्ठयित्वा अस्माकं देशाद् विदेशं निन्युः। तान् ग्रन्थान् अधीत्य वैदेशिकाः हिप्पोक्रेटिस्, गिबन्, मैक्स मुलर, न्यूटन, गैलीलियो, राइट भ्रातृद्वयमेते सर्वे अस्माकं शास्त्राण्यधीत्य आंग्लो भाषायां पुस्तकानि विरचय्य अस्माकं सिद्धान्तान् अस्मान् एव ज्ञापयामाशु। किन्तु न्यूटन प्रागेव आर्यभट्टः माध्याकर्षण शक्ति विषये समग्र विश्वजनान् ज्ञापयामाश। शून्यस्याविष्कारं सर्वप्रथमे भास्कराचार्यः एव अकरोत्। किन्तु वयं किं पठामः? सर्वादौ चीन देशे शून्यस्याविष्कारः संजातः। जगदीश चंद्र बोस महोदयः सर्वादौ दूरदर्शनस्य आविष्कारम् अकरोत्। किन्तु तन्निकटे धनं नासीदिति कारणात् वैदेशिकाः जापान देशस्थजनाः तस्य सिद्धान्तान् नीत्वा वदन्ति। जन लोजी बेयर् सर्वादौ दूरदर्शनम् आविष्कृतवान्। अणुपरमाणु विषये आदौ कणाद गौतमादयः मुनयः आविष्कृतवन्तः। किन्तु वयं विज्ञाने पठामः वैदेशिकाः आविष्कृतवन्तः। प्रकृतिवाद विज्ञान विषये सर्वादौ कपिलमुनिः सांख्यशास्त्रे प्रत्यपादयामास। किन्तु वयं जानीमः सर्वादौ ऋषौ प्रकृतिवाद विज्ञानम् आविष्कृतवान्। वास्तुशास्त्र विषये सर्वादौ मत्स्यपुराणे मयराक्षसः आलोचितवान्। स एव मयराक्षसः प्रधानवास्तुविदासीत्। स एव गृहनिर्माण विज्ञान शैली विषये समग्र प्रपञ्चान् ज्ञापयामाश। किन्तु वयं वदामः वैदेशिकाः आविष्कृतवन्तः। हिप्पोक्रेटिस् महोदयं ग्रीक देशस्य औषधस्य पितामहः इति वदन्ति। किन्तु हिप्पोक्रेटिस् महोदयात् प्राक् ब्रह्मगुप्तः भारते तदौषधस्य आविष्कारम् अकरोत्। अतः हिप्पोक्रेटिस् ग्रीक देशस्य पितामहः अथवा ब्रह्मगुप्त अयमेव विषयः चिन्तनीयः भवति। अस्त्रचिकित्सा विषये अस्माकं भारतस्य वैज्ञानिकाः सुश्रुताः एव सर्वादौ आविष्कार। दूरवीक्षण यंत्रम् अथवा उच्चतामापन यंत्रं सर्वादौ महावीराचार्यः आविष्कृतवान्। तदनु इटाली देशस्य वैज्ञानिक गैलीलियो आविष्कृतवान्। किन्तु वयं पठामः प्रप्रथमे गैलीलियो एव दूरवीक्षणयन्त्रम् आविष्कार इति। योग विज्ञान विषये यदि
आलोकपातं कुर्मः तदा पतञ्जलेः नाम सर्वादौ आयाति। कुतः इत्युक्ते पतञ्जलिः सर्वादौ पतञ्जलि योगदर्शने योगस्य विषये आलोचनाम् अकरोत्। ब्रह्मविज्ञान विषये यदि आलोचयामः तर्हि सर्वादौ शंकराचार्यस्य नाम सर्वे स्मरन्ति। स च आदौ ब्रह्म सत्यं जगन्मिथ्या इति ब्रह्मविज्ञानवादं प्रतिष्ठापयामास। यज्ञविज्ञान विषये यदि दृष्टिं प्रसारयामः तर्हि वेदस्य तथा जैमिनी ऋषेः नाम सर्वैः स्मर्यते। अतः प्रयोजन विज्ञानं, रसायन विज्ञानं, भौतिक विज्ञानं, जैविक विज्ञानं, मनस्तात्विक विज्ञानं, शारीरिक विज्ञानं, आत्मविज्ञानं किमपि वा विज्ञानवस्तु अथवा केपि वैज्ञानिकाः भवन्तु ते सर्वे अस्मद्देशात् आविर्बभूवन् न तु अन्यदेशात्। अतः विज्ञान विषये तथा वैज्ञानिकानां वा विषये यदि वयम् आलोचयामः तदा एवं वक्तुं शक्नुमः यत् संसारं प्रति विज्ञान विषये तथा वैज्ञानिकानां विषये च यावद् योगदानं भारतस्य तथा भारतवासिनां विद्यते नास्ति अन्य कस्यापि देशस्य तद् देशवासिनां तादृशं योगदानम्। अतः अद्य केवलं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य परिचय विषये वयं ज्ञातवन्तः। श्वः भारतीय वैज्ञानिकाः इत्यस्य विषये जानीमः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।